गृहपरिवर्तनस्य विषये किं चिन्तितम्? पुनः तदेव पृच्छति। हठात् भवत्याः मनसि कथं विषयः आगच्छति? कस्य दूरवाणी आगता? माता दूरवाणीं कृतवती, तया सह सम्भाषणं कृतवती। तत्र भवतः कः क्लेशः? भवत्या मात्रा सह भाषते चेत् मम कष्टं नास्ति। किमर्थम् एतादृशान् विचारान् तया सह चर्चयति? मृता अनावश्यकरूपेण सा मध्यप्रवेशं करोति चेत् आवयोः मध्ये कलहः। किं वदति? अनावश्यकम् इति वा? मम माता अनावश्यक सम्भाषणं करोति इति वदति वा? तथा न उक्तवान्। मम आशयः सः न। गतसम्भाषणे भवती एव उक्तवती गृहपरिवर्तनं नापेक्षते, वयम् अत्रैव भविष्यामः, वयम् अन्यत्र गमिष्यामः चेत् भवत्याः पितामह्याः अपि खेदः भवति इति। परन्तु अधुना विपरीतं वदति। भवतः पितामही खिद्यते चेत् अहं किमपि कर्तुं न शक्नोमि। अग्रिममासाभ्यन्तरे गृहम् अन्विष्यतु। अहम् अत्र न भविष्यामि। भो तिष्ठतु, भो तिष्ठतु। हरि ओम्। रश्मि, भवतीं नेतुं कदा आगमिष्यामि? श्वः प्रवासार्थं गन्तव्यं खलु? शीघ्रं सज्जया भवितव्यं। वदतु, कदा आगमिष्यामि? नेतव्यं नास्ति, अहमेव भाटकयानेन आगमिष्यामि। हा, पुनः कश्चन विषयः। श्वस्तनप्रवासं निरस्तीकरिष्यावः। निरस्तीकरिष्यावः वा? किमर्थं? किम् अभवत्? एतावन्ति दिनानि भवती एव वदन्ती आसीत् कुत्रापि गमिष्यावः इति। पिता मास्तु इति उक्तवान्। आवां प्रवासार्थं गच्छावः चेत् भवत्याः पितुः कः क्लेशः? तथा न। तेषु प्रदेशेषु शैत्यम् अधिकं भवति, अनारोग्यं बाधेत, अतः पिता मास्तु इति उक्तवान्। भवत्याः शिरोभ्रमणं जातमस्ति वा? अहं चीटिकानाम् आरक्षणमपि कृतवान् अस्मि। पितुः वचनं धिक्कर्तुम् इच्छा नास्ति, अतः प्रवासं निरस्तीकरिष्यावः। किन्तु रश्मि, शृणोतु। मया यानस्य आरक्षणं करणीयं। दूरवाणीसम्पर्कं कर्तयिष्यामि। किं वदतु? श्रुतवान् वा प्रातः भवतः माता किं वदति स्म इति? किम् उक्तवती? मया उद्योगः त्यक्तव्यः इति। सत्यं, मया सह अपि चर्चां कृतवती। भवती किं निर्णीतवती? अत्र प्रश्नः एव निरर्थकः। अहं विवाहात् पूर्वमेव उक्तवती खलु उद्योगं न त्यक्ष्यामि, अनुवर्तयिष्यामि इति। भवतु, एतावन्ति दिनानि उद्योगं कृतवती खलु, पर्याप्तम्। अधुना माता यद्वदति तद् अङ्गीकरोतु। तथा पश्यामः चेत् अस्माकं गृहे पूर्वकालादारभ्य महिलाः बहिः कार्यं न कृतवत्यः। भवतः गृहे पूर्वकारम् आरभ्य कार्यं न कृतवन्तः इत्यनेन मया त्यक्तव्यः इति नास्ति। एषः मम स्वकीयः निर्धारः। पश्यतु, बहु वादं मा करोतु। एतावन्ति दिनानि उद्योगं कृतवती खलु, पर्याप्तम्। अहं मातरम् उक्तवान् अस्मि, सा उद्योगार्थं न गमिष्यति इति। भवती उद्योगं त्यजन्ती अस्ति, तावदेव। एतस्मिन् विषये चर्चा मास्तु। अस्माकं बालाः अस्माभिः सह प्रीत्या गौरवेण च व्यवहारं कुर्युः, परन्तु पोषकस्थाने तिष्ठद्भिः अस्माभिः तेषां विवाहानन्तरं तेषां वैयक्तिकजीवने वृथा मध्यप्रवेशं कुर्मः चेत् तत् दोषाय भवति। अस्माभिः उत्तम उद्देशेन दत्ताः सूचनाः अपि कदाचित् दम्पत्योः कलहस्य कारणभूताः भवेयुः। अतः कुटुम्बद्वयमपि सीमाम् अनतिक्रम्य दम्पत्योः पूरकतया व्यवहरेत्। तदा प्रीतिः ऐक्यं च वर्धते। मित्राणि, अधुना भवद्भिः दृष्टा कथा एव गुणात्मकरूपेण परिवर्तिता चेत् कथं भविष्यति इति द्रक्ष्यामः। माता दूरवाणीं कृतवती गृहं कदा परिवर्तयिष्यति इति। भवती किम् उक्तवती? गृहं न परिवर्तयिष्यामः, अत्र आनन्देन स्मः इति उक्तवती। माता उक्तवती भवत्याः वैयक्तिकजीवनं न भविष्यति इत्यादिकम्। अहम् उक्तवती उद्योगं कुर्वती, अग्रिमाध्ययनार्थं परीक्षासज्जतामपि कुर्वती अस्मि। गृहसदस्याः मम पठने बहु साहाय्यं कुर्वन्ति। पितामही अपि मिलित्वा वासमेव इच्छति इति उक्तवती। हा, विस्मृतवती। सख्यै दूरवाणी करणीया, अनन्तरं सम्भाषणं करिष्यावः। अस्तु। रश्मि, भवतीं नेतुं कदा आगमिष्यामि? श्वः प्रवासार्थं गन्तव्यं खलु? आम्, मया प्रवासार्थं वस्त्राणि योजनीयानि। शीघ्रम् आगच्छतु। हरि ओम्।
शृणोतु, भवान् जानाति वा पिता किं वदति स्म इति? किं वदति स्म? प्रवासार्थं न गच्छतु, बहु शैत्यं भविष्यति इति। भवती किम् उक्तवती? तत्र शैत्यं भविष्यति इत्येव वयं गमिष्यामः इति उक्तवती। सत्यं। हा, अस्तु, शीघ्रम् आगच्छामि। शैत्यमस्ति। किं वदतु? श्रुतवान् वा? प्रातः भवतः माता किं वदति स्म इति? किम् उक्तवती? मया उद्योगः त्यक्तव्यः इति। सत्यं, मया सह अपि चर्चां कृतवती। भवान् किम् उक्तवान्? अहमुक्तवान् अस्माकं गृहे पूर्वादारभ्य महिलाः कार्यं न कृतवत्यः इत्यस्य अर्थः एतयापि तथा करणीयम् इति नास्ति। तां सागृहम् उद्योगं त्यजतु इति वक्तुं न शक्नुमः इति उक्तवान्। एवं वा? सा न कुपितवती वा? तूष्णीं स्थितवती वा? किञ्चित् खेदः अभवत्। किञ्चित् कालानन्तरं तस्याः अभ्यासः भविष्यति। भवती विवाहात् पूर्वमेव उक्तवती खलु, उद्योगः मम जीवने बहु मुख्यः इति। अतः रश्मि, अधिकं न चिन्तयतु। किञ्चित् कालं कोपं करोति, अनन्तरं तथ्यं ज्ञात्वा समाहिता भविष्यति। दम्पत्योः कश्चन गुणात्मकः परामर्शः। भवतोः सम्बन्धः गाढः भवेत् चेत् परस्परं प्रीतिः, विश्वासः, गौरवं च मुख्यरूपेण भवेत्। भवन्तः वैयक्तिकनिर्धारान् स्वतन्त्रतया स्वीकुर्वन्तु। मित्राणि, अस्माकं सन्तोषस्य आधारस्तम्भः कुटुम्बः। तस्य स्तम्भस्य स्थिरतायै दृढाः सम्बन्धाः आवश्यकाः। अतः दम्पती परिपोषयामः, तौ न नियन्त्रयामः। यतोहि कुटुम्बद्वये अपि सामरस्यं भविष्यति चेत् सन्ततिः यावत् आनन्दः तिष्ठति।